ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वरा प्रणिधानदवा समधि सिद्धिरीश्वरा प्रणिधानः। ॐ शान्ति शान्ति शान्ति। ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वरा प्रणिधानदवा
तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समधि सिद्धिरीश्वर प्रणिध ॐ शान्ति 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 ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समधि सिद्धिरीश्वर प्रणिध ॐ शान्ति शान्ति शान्ति
ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समधि सिद्धिरीश्वर प्रणिध ॐ शान्ति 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 ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समधि सिद्धिरीश्वर प्रणिध
तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समाधि सिद्धिरीश्वर प्रणिध ॐ शान्ति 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 ध्यानहेयः तद्वृत्तायः हेयः तद्वृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्ति निरोधः अभ्यासवैराग्यं निरोधः तन्निरोधः अभ्यासवैराग्यभ्यं तन्निरोधः ईश्वर प्रणिधानदवा समाधि सिद्धिरीश्वर प्रणिध ॐ शान्ति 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 ॐ शान्ति शान्ति
तदवृत्तायः हेयः तदवृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्तिनिरोधः अभ्यसवैराभ्यं निरोधः तन्निरोधः अभ्यसवैराग्यभ्यं तन्निरोधः ईश्वरा प्रणिधानदवा समधि सिद्धिरीश्वरा प्रणिधा शांति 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 ओम शांति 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 ध्यानहेयः तदवृत्तायः हेयः तदवृत्तायः तदा द्रष्टुः स्वरूपेव स्थानं योगाचित्तवृत्तिनिरोधः अभ्यसवैराभ्यं निरोधः तन्निरोधः अभ्यसवैराग्यभ्यं तन्निरोधः तदा द्रष्टुः स्वरूपेव ईश्वरा प्रणिधानदवा योगाचित्तवृत्तिनिरोधः
अभ्यसवैराभ्यं निरोधः तन्निरोधः अभ्यसवैराग्यभ्यं तन्निरोधः ईश्वरा प्रणिधानदवा प्रणिधानदवा समधि